हाँ ठीक। एकः ग्रामः अस्ति, तस्य ग्रामस्य समीपे एकः मार्गः अस्ति। तस्मिन् मार्गे एकः कृष्णकायः शिलाखण्डः आसीत्। सः शिलाखण्डः मार्गमध्ये एव आसीत्। बहवः जनाः तस्मिन् मार्गे गमनं कुर्वन्ति, आगमनं कुर्वन्ति। गमनागमनसमये सर्वेषां जनानां पादघातः भवति। सर्वे जनाः बहु कष्टम् अनुभवन्ति, परन्तु सर्वे जनाः स्वस्वमार्गे गच्छन्ति। एकदिवसे तस्मिन् मार्गे एकः साधुः आगच्छति स्म। शिलाखण्डेन सह तस्य पादघातः अभवत्। सः अतीव कष्टम् अनुभूतवान्। सः चिन्तितवान्, यथा कष्टम् अहम् अनुभूतवान् तथैव कष्टं सर्वे जनाः अनुभवन्ति। अतः सः बहु प्रयत्नं कृत्वा तं शिलाखण्डं तस्मात् मार्गात् उत्पाट्य सः बहिः क्षिप्तवान्, स्वमार्गे गतवान्। सः शिलाखण्डः लुठित्वा लुठित्वा एकस्य वृक्षस्य मूले स्थिरः अभवत्। दैवात् सः वृक्षः बिल्ववृक्षः आसीत्। सः शिलाखण्डः बिल्ववृक्षस्य मूले रात्रौ सः स्थिरः अभवत्। प्रातःकाले ग्रामस्य जनाः काष्ठकर्तनार्थं तत्र अरण्यं प्रति समागताः। ते सर्वे दृष्टवन्तः, बिल्ववृक्षस्य मूले एकः कृष्णकायः पाषाणखण्डः अस्ति। ते सर्वे बहु आनन्दिताः, आश्चर्यचकिताः च अभवन्। ग्रामस्य जनाः सर्वे चिन्तितवन्तः, अहो अस्माकं सर्वेषाम् अतीव आनन्दस्य विषयः, सौभाग्यस्य विषयः यत् भगवान् शङ्करः कैलासं परित्यज्य शिवलिङ्गरूपेण अस्माकं ग्रामं समागतः। ते सर्वे जनाः स्वग्रामं गत्वा तत्र उच्चैः उक्तवन्तः, आगच्छन्तु आगच्छन्तु सर्वे जनाः, पश्यन्तु अस्माकं ग्रामस्य अतीव सौभाग्यम् अभवत् यत् भगवान् शङ्करः शिवलिङ्गरूपेण अस्माकं ग्रामं प्रति समागतः। बहवः जनाः आगतवन्तः। ते सर्वे दृष्टवन्तः, सर्वे आनन्दतुन्दिलाः अभवन्। ते सर्वे तस्य वृक्षस्य मूले एकस्य चत्वरस्य निर्माणं कृतवन्तः। अनन्तरं तस्य शिलाखण्डस्य शिवलिङ्गरूपेण तत्र प्रतिष्ठां कृतवन्तः। ब्राह्मणाः वेदघोषं कृतवन्तः। सर्वेपि भक्ताः बहुविध पूजा सामग्रीं गृहीत्वा तत्र समागताः। सर्वे जनाः तत्र प्रथमं तस्य शिलाखण्डस्य शिवलिङ्गरूपेण प्रतिष्ठां कृतवन्तः। जलेन स्नानं कृतवन्तः। अनन्तरं दुग्धधारया स्नानं कृतवन्तः। अनन्तरं नवनीतलेपनं कृतवन्तः। अनन्तरं धूप दीप गन्ध माल्य चन्दनद्वारा तस्य 16 उपचारपूजां कृतवन्तः। ग्रामस्य सर्वे जनाः आनन्दिताः। प्रतिदिनं तत्र महोत्सवः प्रचलति। प्रतिदिनं तत्र आनन्दः प्रचलति। प्रतिदिनं वेदघोषः, प्रतिदिनं कीर्तनानि। इत्युक्ते सः शिलाखण्डः अतीव आनन्देन तिष्ठति। सः वृक्षः अपि अतीव आनन्देन तिष्ठति। एषा कथा काल्पनिकी अस्ति। बहुकालः गतः। सः शिलाखण्डः प्रतिदिनं दुग्धस्नानं, प्रतिदिनं नवनीतलेपनं, प्रतिदिनं पूजां प्राप्य अतीव आनन्दितः आसीत्। सः वृक्षः अपि अतीव आनन्दितः आसीत्। कारणं जनाः अन्येषां वृक्षाणां कर्तनं कृतवन्तः, परन्तु सः वृक्षः देववृक्षः अस्ति। देववृक्षस्य एकं पत्रमपि न कोऽपि लुनाति स्म। अतः सः वृक्षः शाखाः प्रशाखाः विस्तार्य महावृक्षः अभवत्। सः वृक्षः अतीव आनन्देन तिष्ठति। कारणं प्रतिदिनं दुग्धधारा, प्रतिदिनं जलस्य धारा यत् शिवलिङ्गस्य उपरि जनाः प्रवाहयन्ति तत्सर्वं सः वृक्षः एव पिबति। जनाः अन्येषां वृक्षाणां मूले जलदानं न कुर्वन्ति, परन्तु एषः देववृक्षः, अतएव सर्वे जनाः एतस्य वृक्षस्य मूले एव जलदानं कुर्वन्ति स्म।
जनाः अन्येषां वृक्षाणां कर्तनं कुर्वन्ति, परन्तु एषः देववृक्षः, अतः न कोऽपि एतस्य कर्तनमपि करोति स्म। इत्युक्ते दीर्घकालपर्यन्तं सः वृक्षः अतीव आनन्देन शाखाः प्रशाखाः विस्तार्य आनन्देन तिष्ठति, सः शिलाखण्डः अपि आनन्देन तिष्ठति। बहुकालः गतः। एकदा वृक्षस्य शिलाखण्डस्य च उभयोर्मध्ये कलह अभवत्। कलहस्य कारणम् अहङ्कारः। वृक्षः उक्तवान्, रे शिलाखण्ड, किञ्चित् स्वभूतकालं स्मरतु भवान्। भवान् कुत्र पतितः आसीत्? मार्गमध्ये पतितः आसीत्। गमनागमनं कुर्वन्तः जनाः प्रतिदिनं भवतः शिरसि पादघातं कृतवन्तः। भवान् धूलिधूसरित शरीर आसीत्, परन्तु यदा भवान् मम चरणतले शरणं गृहीतवान् तदा आरभ्य भवतः पूजा प्रचलति। मम चरणतले आगतवान् इति कारणेन जनाः भवन्तं देवरूपेण सर्वे जनाः पूजयन्ति। कस्य प्रतापेन? मम प्रतापेन। सः शिलाखण्डः अपि उक्तवान्, रे वृक्ष, किञ्चित् लज्जां कुरु। इतः पूर्वं भवतः मूले न कोऽपि जनः जलदानं कृतवान्। इतः पूर्वं यथा अन्य वृक्षाः सन्ति तथैव भवतः स्थितिः आसीत्, परन्तु यदा आरभ्य अहम् अत्र आगतवान्, अहं देवरूपेण पूज्ये इति कारणेन भवान् अपि मम कारणेन पूज्यते। जनाः अन्येषां वृक्षाणां मूले जलदानं न कुर्वन्ति, परन्तु सर्वे जनाः भवतः मूले जलदानं कुर्वन्ति, कारणम् अहमस्मि इति कारणेन। जनाः मम शिरसि प्रतिदिनं जलस्य दुग्धस्य धारां प्रवाहयन्ति, किम् अहं तत् पिबामि? अरे भवान् पिबति, भवान् आनन्देन तिष्ठति, प्रतिदिनं जलं पिबति, प्रतिदिनं दुग्धं पिबति, प्रतिदिनं भवान् आनन्देन तिष्ठति, तत् कस्य कारणेन? मम कारणेन। शिलाखण्डः वदति, रे वृक्ष, मम कारणेन भवतः पूजा भवति। वृक्षः वदति, रे शिलाखण्ड, मम कारणेन भवतः पूजा भवति इति उभयोर्मध्ये अहङ्काररूपेण महान् कलहः अभवत्। अन्ते निर्णयः गृहीतः, विच्छेदः। इतः परं मिलित्वा न तिष्ठावः, इतः परं विच्छेदं कुर्वः इति चिन्तयित्वा प्रातःकालतः पूर्वम्, इत्युक्ते सूर्य उदयतः पूर्वं शिलाखण्डः तस्य वृक्षस्य मूलं परित्यज्य अन्यत्र लुठितवान्। अपि च लुठित्वा नद्याः तीरे वालुकाशय्यायां सः स्थिरः अभवत्। वृक्षः अन्यत्र, शिलाखण्डः अन्यत्र। प्रातःकाले ग्रामस्य जनाः विविध पूजा सामग्रीं हस्ते गृहीत्वा देवपूजां कर्तुं वृक्षस्य मूलं समागताः। ते सर्वे दृष्टवन्तः, अहो आश्चर्यं, वृक्षः अस्ति परन्तु देवः नास्ति। देवः कुत्र गतवान्, देवः कुत्र गतवान् इति सर्वे तत्र अन्वेषणं कृतवन्तः, परन्तु देवः कुत्रापि न मिलितवान्। अनन्तरं सर्वे ग्रामस्य जनाः अतीव दुःखिताः। ते सर्वे स्वस्वगृहं प्रतिनिवृत्ताः अभवन्। परन्तु ग्रामस्य केचन लोभिनः युवकाः ते चिन्तितवन्तः, यदि देवः नास्ति तर्हि देववृक्षस्य कोऽपि महिमा अस्ति वा? नास्ति। यदि देवः नास्ति तर्हि आगच्छन्तु, एतस्य वृक्षस्य कर्तनं करिष्यामः इति चिन्तयित्वा ते केचन लोभिनः ग्रामस्य युवकाः कुठारादिकं हस्ते गृहीत्वा तं वृक्षम् आरूढवन्तः। अनन्तरं तस्य वृक्षस्य शाखाः प्रशाखाः छिन्नवन्तः। बहुकालतः सः वृक्षः दुग्धं पीतवान्, जलं पीतवान् महावृक्षः आसीत्। न कोऽपि जनः तस्य देववृक्षस्य कर्तनं पूर्वं कृतवान्। अतः महावृक्षः आसीत् इति कारणेन ते सर्वे युवकाः अधिकम् अस्माकं काष्ठप्राप्तिः भविष्यति इति चिन्तयित्वा तस्य वृक्षस्य
शाखाः प्रशाखाः सर्वं छिन्नवन्तः। सः वृक्षः पूर्णतया मुण्डितः अभवत्। सः वृक्षः बहुरोदनं कृतवान्, परन्तु न कोऽपि जनः तस्य रोदनं श्रुतवान्। तस्य वृक्षस्य मुण्डनम् अभवत्। सः शिलाखण्डः नद्याः तीरे पतितः आसीत्। नद्याः तीरे बालुकाशय्यायां सः स्थिरः आसीत्। प्रातः काले यदा तस्य उपरि बालसूर्यस्य किरणः पतति स्म तदा तस्य शरीरात् ज्योतिः निस्सरति स्म। कारणं दीर्घकालपर्यन्तं दुग्धस्नानं, दीर्घकालपर्यन्तं नवनीतलेपनम् इति कारणेन तस्य शरीरम् अतीव सुन्दरं मसृणं सुन्दरम् आसीत्। इति कारणेन तस्य शरीरात् ज्योतिः निस्सरति स्म। तस्मिन् समये एकः चर्मकारः नदीपारं करोति स्म। सः चर्मकारः दृष्टवान्, अपि च बहु आश्चर्यम् आनन्दं च प्राप्तवान्। सः चिन्तितवान्, नद्याः तीरे एकः मणिः पतितः अस्ति, सः मणिः अतीव उज्ज्वलः दृश्यते सूर्यकिरणेन इति चिन्तयित्वा सः शनैः शनैः तस्य शिलाखण्डस्य समीपम् आगतवान्। सः शिलाखण्डं स्वहस्ते गृहीतवान्। सः दृष्टवान्, एषः मणिः नास्ति परन्तु उत्तमः शिलाखण्डः अस्ति इति चिन्तयित्वा सः अतीव आनन्दितः अभवत्। अपि च तं शिलाखण्डं सः स्वकार्यालयं नीतवान्। भवन्तः जानन्ति, चर्मकारस्य समीपे एकः महान् शिलाखण्डः अथवा कश्चन अयः भवति। तस्य उपरि सः पादत्राणं स्थापयित्वा तत्र किलकसन्धानं करोति। तस्य समीपे एतादृशः शिलाखण्डः पूर्वं न आसीत्। अतः तं शिलाखण्डं प्राप्य सः चर्मकारः अतीव आनन्दितः अभवत्। तं शिलाखण्डं स्वकार्यालये स्थापयित्वा तस्य शिरसि गमनागमनं कुर्वतां जनानां पादत्राणं स्थापयित्वा सः किलकसन्धानं कृतवान्। वार्ता समाप्ता।